इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। विदेशमन्त्री डॉक्टर एस जयशंकरः हनोई नगरे 18 भारत वियतनाम संयुक्तायोगस्य उपवेशनस्य सह अध्यक्षतां कृतवान्। उच्चतमन्यायालयेन निर्वाचन बॉण्ड योजनां विरुध्य अभ्यर्थनानि 5 न्यायाधीशानां संविधानसमूहं प्रति प्रेषितानि। कुख्याते निठारी प्रकरणे अभियुक्तौ सुरिंदर कोली, मोनिंदर सिंह पंधेरः च मृत्युदण्डात् इलाहाबाद उच्च न्यायालयेन मोचितौ। हिमाचल प्रदेशे ऋतु परिवर्तन चक्रं पुनरेकवारं कष्टकर जीवनाय कारणजातमस्ति। अत्यधिक तुषारपातेन लाहौल स्पीति, किन्नौर, कुल्लू, चंबा जनपदेषु च जनजीवनं दुष्करं जायमानमस्ति। इस्राएल देशीयः सेनायाः प्रवक्ता डैनियल हैगरिः उक्तवान् यत् न किमपि युद्धावसानमस्ति, हमासेन सह संघर्षः प्रचलत्येवेति। अपि च पुरुषाणां क्रिकेट विश्वचषक स्पर्धायाम् अद्य ऑस्ट्रेलिया श्रीलङ्कयोर्मध्ये संघर्षः लखनऊ नगरस्य श्री अटल बिहारी वाजपेयी एकाना क्रिकेट क्रीडाङ्गणे समायोज्यते। अथ वार्ताः विस्तरेण। विदेशमन्त्री डॉक्टर एस जयशंकरः हुनोई नगरे 18 भारत वियतनाम संयुक्तायोगस्य उपवेशनस्य सह अध्यक्षतां कृतवान्। उपवेशनेस्मिन् राजनीतिक, रक्षा, सागरीय सुरक्षा, न्यायिक, व्यापार, वाणिज्यिक, निवेश, ऊर्जा विकास, शिक्षा प्रशिक्षण, विज्ञान प्रौद्योगिकी सदृशाः अनेके विषयाः सम्मिलिताः आसन्। उच्चतम न्यायालयेन निर्वाचन बॉण्ड इति योजनां विरुध्य अभ्यर्थनानि 5 न्यायाधीशानां संविधान समूहं प्रति सम्प्रेषितानि। भारतस्य मुख्य न्यायाधीशः डी.वाई. चन्द्रचूडः उक्तवान् यत् प्रकरणस्य वादश्रवणम् अस्य मासस्य 30 दिनाङ्के भविष्यति। अवधेयं वर्तते यत् निर्वाचन बॉण्ड योजनां विरुध्य अभ्यर्थनानि मुख्यरूपेण प्रकरणयोः द्वयोः केन्द्रितानि सन्ति। प्रकरणौ च आस्तां यत् राजनीतिकदलैः गुप्तदातृभिः धनग्रहणं, तस्य वैधीकरणम् अथ दलानां वित्तपोषणविषये जनानां सूचनाभावः इति। कुख्याते निठारी प्रकरणे अभियुक्तौ सुरिंदर कोली, मोनिंदर सिंह पंधेरः च मृत्युदण्डात् इलाहाबाद उच्च न्यायालयेन मोचितौ। प्रकरणोऽयं पञ्चषडुत्तर-2000 अस्ति, यत्र बालानां नृशंसहत्यादीनां सूचनाः आसन्, यत्र निम्नस्तरीयेन न्यायालयेन च मृत्युदण्डः घोषितः आसीत्। हिमाचल प्रदेशे ऋतुपरिवर्तनचक्रं पुनरेकवारं कष्टकर जीवनाय कारणभूतमस्ति। अत्यधिक तुषारपातेन लाहौल स्पीति, किन्नौर, कुल्लू, चंबा जनपदेषु च जनजीवनं दुष्करं जायमानमस्ति। नवरात्र्यावसरे सम्मर्दभूतेषु शक्तिस्थलेषु विशेषतः मंडी जनपदस्य शिकारी देवी मन्दिरे, शिमला जनपदस्य नरकण्डायाञ्च हिमधवलता सर्वत्र व्यावृता दरीदृश्यते। सिरमौर जनपदस्य चुरधारमपि तुषारधवलमस्ति। ऋतुविज्ञान विभागेन हिमाचल प्रदेशः शीघ्रमेव पूर्णतया शीताक्रांतो भविष्यतीति भविष्यवाणीपूर्वकम् अत्यधिक संभावित वर्षया सह तुषारपातार्थञ्च पीतसञ्चेतना प्रकाशितास्ति। इस्राएल देशीय सेनायाः प्रवक्ता डैनियल हैगरी उक्तवान् यत् साम्प्रतं यावत् कथमपि युद्धावसानं नास्ति, हमासेन सह संघर्षः प्रचलति। अस्माकं वार्ताहरः संसूचितवान् यत् गाजायां स्थितिः गभीरास्ति, यतोहि इस्राएल गाजा क्षेत्रयोः निवासिनः काठिन्यं भजन्तः सन्ति। रक्षामंत्री अथ वरिष्ठ भाजपेति दलस्य नेता श्री राजनाथ सिंहः अद्य तेलंगानायाः हैदराबाद नगरे नैर्वाचनिक सम्मर्दं सम्बोधयन् उक्तवान् यत् बीआरएस इति प्रशासने तथा हि मुख्यमंत्री के चंद्रशेखर राव इत्यस्य कार्यकाले प्रदेशेऽस्मिन् भ्रष्टाचार व्यभिचारयोः वृद्धिः नैरन्तर्येण वरिवर्धते। सः जम्मी कुंतायां हजूराबाद निर्वाचन क्षेत्रे नैर्वाचनिक सभामेकां सम्बोधयन्नासीत्। यद्धि करीमनगर जनपदे आयाति, तेन मुख्यमन्त्रिणः परिजनाः अपि भ्रष्टाचारिक संलिप्ततासु निमग्नाः सन्तीति प्रोक्तम्।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। कांग्रेस नेता राहुल गांधी पूर्वोत्तरीय राज्ये आगामिनं विधानसभा निर्वाचनम् आलक्ष्य दलप्रत्याशीनां प्रचाराय मिजोरम राज्यस्य द्विदिवसीय यात्रायाम् अद्य आइजोल नगरं सम्प्राप्तवान्। असौ चानमारी सन्धिस्थानतः राजभवनपर्यन्तं पदयात्रां विधास्यति। सहैव राज्यपालस्य गृहं निकषा एकां जनसभामपि सम्बोधयिष्यति। भारतीय ऋतुविज्ञान विभागेन कथितं यत् श्वः यावत् पूर्वोत्तरीय भागेषु वृष्टिः भविष्यति। विभागेन संसूचितं यत् अग्रिमयोः द्विदिवसयोः तमिलनाडु केरल राज्ययोः अतिवृष्टिः भविष्यति। अद्य जम्मू कश्मीर लद्दाख गिलगित बाल्टिस्तान मुजफ्फराबाद हिमाचल प्रदेश उत्तराखंड हरियाणा चंडीगढ़ पंजाब राज्यानां पृथक् पृथक् स्थलेषु घोषविद्युतेन सह मध्यमा वृष्टिः भविष्यति। तत्रैव उत्तर प्रदेश राजस्थानयोः केषुचित् भागेषु अद्य वृष्टेः संभावना दरीदृश्यते। 19 दिनाङ्कं यावत् अंडमान निकोबार द्वीप समूहस्य अधिकांशेषु स्थलेषु अल्प मध्यम वृष्ट्योः संभावना अस्ति। पथ परिवहन अथ राजमार्ग मन्त्रिणा नितिन गडकरिणा अद्य दिल्ल्यां प्रचल्यमानानां राष्ट्रीय राजमार्ग परियोजनानां प्रगतेः समीक्षा कृता। अत्रावसरे दिल्ल्याः उपराज्यपालः विनय कुमार सक्सेना, केन्द्रीय संस्कृति राज्यमन्त्री मीनाक्षी लेखी, अन्ये वरिष्ठ अधिकारिणश्च उपस्थिताः आसन्। मन्त्रालयः दिल्लीं निकषा दिल्ल्याञ्च 65,000 कोटिरूप्यकाणां व्ययेन विभिन्नाः परियोजनाः कुर्वन्नस्ति। परियोजनानाम् उद्देश्यं जनेभ्यः यातायात सम्मर्देन प्रदूषणेन च मुक्तिरस्ति। राष्ट्रीय राजधानी क्षेत्रं दिल्ली इत्यस्य वायोः गुणवत्ता निरन्तरतया अवनतिं गच्छति। केन्द्रीय प्रदूषण नियन्त्रण संघानुसारि गुणवत्तानुक्रमणिका 1+2 स्थिरा अस्ति, या हि निम्नत्वे परिगण्यते। इतः परं यथायथं वृद्धिमाप्नोति तथैव निम्नताचक्रमपि अधोऽधः गच्छतीति परिमाप्यते। आगामी मासस्य 14 दिनाङ्कतः गंगोत्रीधाम्नः कपाटानि षण्मासेभ्यः पिहितानि जायन्ते। देवालय समित्या एकस्मिन् वक्तव्ये उक्तमस्ति यत् अन्नकूटपूजनोपरान्तं मध्याह्ने पादोन 12वादनतः गंगोत्रीधाम्नः कपाटानि पिहितानि भविष्यन्ति। तस्मिन्नेव दिने च गोवर्धनपूजनोत्सवः अपि समाचरिष्यते। अग्रिमदिवसतः इत्युक्ते 15 नवम्बरतः यमुनोत्रीधाम्नः अपि द्वारपिधानं शैत्याधिक्यत्वात् पारम्परिकतया च षण्मासेभ्यः भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः दृश्य श्रव्य परान्तर्जालीय माध्यमेन अस्य वर्षस्य वैश्विक सामुद्रिक भारत सम्मेलनस्य 3य संस्करणस्य उद्घाटनं करिष्यति। शिखर सम्मेलनमिदं श्वः आरभ्य अस्य मासस्य 19 दिनाङ्कं यावत् मुम्बई नगरे आयोजयिष्यते। कार्यक्रमेऽस्मिन् प्रधानमन्त्री भारतीय सागरीय नील अर्थव्यवस्थायै दीर्घकालिक रूपरेखा अमृतकालदृष्टिः 47-उत्तर-2000 इत्येतस्य अनावरणमपि करिष्यति। इयं रूपरेखा जलपोतस्थानक सौविध्यानां संवर्धनाय, सततप्रणालीनां विस्ताराय, अन्ताराष्ट्रिय सहयोगस्य प्रवर्धनाय च कार्यं विधास्यति। प्रधानमन्त्री भारतीय सामुद्रिक रूपरेखा अर्थव्यवस्थायै अमृतकालस्य शताब्दलक्ष्यम् अमृतकाललक्ष्यं 47-200 इत्यस्य अनुरूपं 23,000 कोटिरूप्यकाणां विभिन्नाः परियोजनाः उद्घाटयिष्यति, शिलान्यासं च करिष्यति। पुरुषाणां क्रिकेट विश्वचषक स्पर्धायाम् अद्य ऑस्ट्रेलिया श्रीलङ्कयोर्मध्ये संघर्षः जायमानोऽस्ति। क्रीडेयं लखनऊ नगरस्य श्री अटल बिहारी वाजपेयी एकाना क्रिकेट क्रीडाङ्गणे समायोज्यते। प्रथमतः क्रीडता श्रीलङ्का दलेन पथुमा निशंका कुशल परेरा इत्यनयोः योगदानेन उत्तमारम्भः कुर्वता सपाद शतधावनाङ्काः 21 प्रक्षेपकेष्वेव विरचिताः इति वार्ताः।